ओं जातवेदसे सनमामसोमवनाति यतो निदहाति वेदः सनः परिषदतु दुर्गान् विस्मानावेव सिन्धुं दुरिताच्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जिष्टां दुर्गां देवेगं शरणमहं प्रपद्ये सुतरसुतरसे नमः। अग्ने त्वं पारजानव्य अस्मान् स्वस्तिभिर्ते दुर्गान् विस्वा पोश्च पृथ्वी बहुलान् व्रवे भवातोकायतनयाय संयोः विश्वानिना दुर्गः जातवेदस्सिन्धुं न नामादरितातिपर्षे अग्ने अत्रिवन्मनसा गृह्णानोऽस्माकं बोध्यपिता तनूनां पृतनाजितकं सहमानमग्रमग्निं हव्यो प्रमात् सतस्तातो सनपर्षदतु दुर्गान् विस्माक्षामद्देवोति दुरिताचग्निः प्रत्नोषिकमेढ्य अध्वरेषु सनाच्च होतानव्यत्सत्से स्वां च आग्ने तरुवं पिप्रे स्वासुभ्यं च सौभगमाय जस्वा वभिर्जिष्टमय जोनिषिक्तं तवेन्द्रविष्णोर्न सञ्चर्यमा नाकस्सपृष्टमभिसंवसानो वैष्णवीं लोकहिमादयन्तां कात्यायना च विद्महे कन्याकुमार धीमहि तन्नो दुर्गिप्रचोदयात्। ओं शान्तिः शान्तिः शान्तिः।